महर्षि स्वामी दयानंद सरस्वती गुणदर्पणम श्लोक रचयिता पंडित आनंद तीर्थ शर्मा आत्मकूरु कर्नूलु जिल्ला तेलुगु अनुवादकुलु वाचस्पति डॉक्टर मर्री कृष्णा रेड्डी विश्वानि देव सवितः श्रुत्या देवं स्तुवन् ब्रधीहि यो राजते स एवासौ दयानन्दः सरस्वती यस्य वाणी वेदवाणी स्त्रीणां पुंसां शुभप्रदा स एव राजते लोके दयानन्दः सरस्वती यस्य वाणी सुनृता च दुर्वाग्गर्वापहारिणी स एवाध्वरतत्त्वज्ञो दयानन्दो विराजते गुणाधिक्यं येन भवे वेदस्यार्थः स एव हि इत्थमाघोषणं कुर्वन् दयानन्दो विराजते न वा वुये तन्म्रियसे श्रुतेरर्थं प्रबोधयन् राजते सर्ववेदज्ञो दयानन्दो महान् ऋषिः वेदार्थज्ञानरत्नानि सर्वेभ्यो वितरन् सदा यो राजते स एवासौ दयानन्दो महान् ऋषिः अज्ञानध्वान्तसूर्यो यो दास्यबन्धविमोचकः स एव वैदिकः प्राज्ञो दयानन्दो विराजते न त्वहं कामये मोक्षं कामये प्राणिनां सुखम् इत्थमाघोषणं कुर्वन् दयानन्दो विराजते श्रौतयज्ञेषु सर्वत्र पशुहिंसा निवारिता इत्थमाघोषणं कुर्वन् दयानन्दो विराजते यथेमां वाचं कल्याणीं श्रुतिं सम्यक् प्रबोधयन् वेदावनः स एवासौ दयानन्दो विराजते वैदिकग्रन्थरत्नानां प्रणेता वैदिकोत्तमः धर्मज्ञः पावनः श्रीमान् दयानन्दो विराजते आघोषणं च यस्येदं कथं काशी विदुष्मति श्रुत्यर्धज्ञः स एवासौ दयानन्दो विराजते दीक्षितो ब्रह्मचर्येयः परब्रह्मणि यो रतः स एव वेदशास्त्रज्ञो दयानन्दो विराजते भारतस्वातन्त्र्यपोतकर्णधारो गुणोज्ज्वलः दयानन्दो महाधन्यो जयता जगतीतले महोदात्तो महानन्दो वेदवेदाङ्गभास्करः सत्यार्थप्रकाशकर्ता दयानन्दो विराजते ऋग्यजुस्सामाधर्वाख्यवेदानां च समुद्धतिः स्वीकृता येन स श्रीमान् दयानन्दो विराजते वेदानां भाष्यकर्ता यो गोषु कारुण्यविग्रहः स एव श्रीदयानन्दो जयता जगतीतले पारं वेत्ति दयानन्दो
वाग्देव्याः सुविचक्षणः पारं वेत्ति च वाग्देवी दयानन्दस्य सद्गुरोः अवतारो यो हि वेदानां सांगानां धरणीतले पुंभावभारती स श्रीदयानन्दो विराजते आर्यो वेदार्थतत्त्वज्ञो धर्मरक्षणसक्षणः गायत्री मंत्र सचिवो दयानन्दो विराजते आर्याणां च समाजे यः समर्थोऽभिनवो मनुः स एव श्रीदयानन्दो नाभिदे राजते सदा आढ्यो योगी महान् देवः करुणावरुणालयः युगप्रवर्तको भाति दयानन्दः सरस्वती पाखण्डखण्डनो मान्यः श्रुतितत्त्वप्रकाशकः सरस्वती दयानन्दो जयता जगतीतले नव्यो यास्कमुनीन्द्रो यः सत्यार्थानां प्रकाशकः स एव श्रीदयानन्दो राजते पुण्यवान् वशी आर्याभिविनयकर्तायः संस्कारविधिबोधकः मूलशङ्कर एवासौ दयानन्दो विराजते।